मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् 18 अभ्यासं पठामः। एतस्य अभ्यासस्य प्रथमः भागः आरभ्यते। अस्मिन् अभ्यासे वयं क्त प्रत्ययं पठामः। पूर्वभागे वयं तुमुन्, क्त्वा, ल्यप् च इति प्रत्ययानां विषये पठितवन्तः। यथा तुमुन्, क्त्वा, ल्यप् इत्येतेषां योजनं धातुभिः सह भवति, तथैव क्ता इति प्रत्ययः अपि धातुभिः सह योज्यते। ज्ञा इति धातुना सह क्त प्रत्ययस्य योजनेन ज्ञाता इति भवति। क्री इति धातुना सह क्त प्रत्ययस्य योजनेन क्रीता इति भवति। श्रु इति धातुना सह क्ता प्रत्ययस्य योजनेन श्रुता इति भवति। एवमेव कृ इति धातुना कृता, शक् इति धातुना सह शक्ता, मुच् इति धातुना सह मुक्ता इत्यादीनि रूपाणि भवन्ति। ध्यानेन पश्यन्तु। अत्र सर्वत्र ज्ञाता, क्रीता, श्रुता, कृता, शक्ता, मुक्ता इति ता इत्येव श्रूयते खलु। प्रत्ययः वर्तते क्ता इति, परन्तु श्रूयते ता इति। कथमेवम्? एषः विषयः तुमुन्, क्त्वा, ल्यप् इत्यादि प्रत्ययानां पठनसमये अस्माभिः ज्ञातः। स्मरन्ति खलु? यथा तुमुन् इत्यत्र तुम् अवशिष्टः भवति। यथा स्ना तुम् इति मेलनेन स्नातुम् इति, पा तुम् इति मेलनेन पातुम्। क्त्वा इत्यत्र त्वा इति अवशिष्टः भवति। यथा स्ना त्वा इति मेलनेन स्नात्वा इति, ज्ञा त्वा इति च मेलनेन ज्ञात्वा इति भवति। ल्यप् इत्यत्र य इति अवशिष्टः भवति। यथा आ नी य इति मेलनेन आनीय इति भवति। वि ज्ञा य इति मेलनेन च विज्ञाय इति भवति। तथैव अत्रापि क्ता इति प्रत्यये ककारः न भवति, अपि च ता इत्यंशः एव भवति। अतः एव सर्वत्र ता इत्यंशः एव दृश्यते। क्त प्रत्ययान्ताः शब्दाः त्रिषु लिङ्गेषु भवन्ति। यथा पुल्लिङ्गे कृ धातुना सह क्त प्रत्ययस्य योजनेन कृतः इति रूपं भवति। स्त्रीलिङ्गे कृता इति भवति। नपुंसकलिङ्गे च कृतम् इति भवति। अधुना अधोलिखितस्य प्रश्नस्य उत्तरं वदन्तु। अनद्यतनभूतकाले कः लकारः भवति? सम्यक्, लङ्लकारः भवति। यथा गोविन्दः ह्यः ग्रामम् अगच्छत्। अत्र अगच्छत् इति क्रियापदं लङ्लकारे भूतकाले च अस्ति। भूतकाले क्त इति प्रत्ययः अपि भवति। अधुना उपर्युक्तवाक्यं क्त प्रत्ययस्य प्रयोगं कृत्वा लिखामि। गोविन्दः ह्यः ग्रामं गतः इति वाक्यं भवति। एवमेव अन्यानि कानिचन वाक्यानि पश्यन्तु। बालकेन परह्यः रोटिका खादिता। परह्यः अर्थात् परसो, खादिता अर्थात् खाई गई। अतः खादिता इति क्त प्रत्ययान्तः भूतकाले वर्तते इति ज्ञायते। मया ह्यः लेखनी क्रीता। ह्यः अर्थात् बीता हुआ कल,
क्रीता अर्थात खरीदी अथवा खरीदी गई। क्रीता इति पदे क्त प्रत्ययः श्रूयते। अत्रापि एतस्य प्रयोगः भूतकाले कृतः अस्ति। तेन प्रातः दुग्धं पीतम्। प्रातः अर्थात सुबह, पीतम् अर्थात पिया अथवा पिया गया। पीतम् इत्यत्रापि क्त प्रत्ययः अस्ति। तया अधुना एव स्थालिका प्रक्षालिता। अधुना अर्थात अभी, प्रक्षालिता अर्थात धोई अथवा धोई गई। प्रक्षालिता इत्यत्र क्त प्रत्ययः अस्ति। अध्यापकेन एषः पाठः गतमासे पाठितः। गतमासे अर्थात पिछले महीने, पाठितः अर्थात पढ़ाया अथवा पढ़ाया गया। पाठितः इत्यत्रापि क्त प्रत्ययः अस्ति। अनेन ज्ञायते क्त इति प्रत्ययः भूतकाले भवति इति। सावधानेन एतत् वाक्यद्वयं पश्यन्तु। दिनेशः 3 पुस्तकानि अपठत्। एतत् वाक्यं कर्तरि वर्तते। दिनेशेन 3 पुस्तकानि पठितानि। एतत् वाक्यं कर्मणि वर्तते। अधुना विवरणं करोमि। प्रथमवाक्यं पश्यन्तु। दिनेशः 3 पुस्तकानि अपठत्। अत्र कर्तृपदं किमस्ति? दिनेशः। कर्तृपदं कस्मिन् वचने वर्तते? एकवचने। कर्तृपदं कस्मिन् पुरुषे अस्ति? प्रथमपुरुषे। कर्मपदं किं? पुस्तकानि। कर्मपदं कस्मिन् वचने वर्तते? बहुवचने। कर्मपदं कस्यां विभक्तौ अस्ति? द्वितीया विभक्तौ। क्रियापदं किम्? अपठत्। क्रियापदं कस्मिन् वचने वर्तते? एकवचने। क्रियापदं कस्मिन् पुरुषे अस्ति? प्रथमपुरुषे। अनन्तरं कर्तृपदं कस्यां विभक्तौ वर्तते? प्रथमा विभक्तौ वर्तते। यदा वाक्ये कर्तृपदं क्रियापदं च समाने एव वचने भवतः, समाने पुरुषे च भवतः, कर्तृपदं प्रथमा विभक्तौ च भवति, कर्मपदं द्वितीया विभक्तौ च वर्तते, तदा तत् वाक्यं कर्तरि वर्तते इति ज्ञातव्यम्। द्वितीयवाक्यं पश्यन्तु। दिनेशेन 3 पुस्तकानि पठितानि। कर्तृपदं किं? दिनेशः। अत्र कर्तृपदं कस्मिन् वचने वर्तते? एकवचने। कर्तृपदं कस्यां विभक्तौ अस्ति? तृतीया विभक्तौ। कर्मपदं किं? पुस्तकानि। कर्मपदं कस्यां विभक्तौ अस्ति? प्रथमा विभक्तौ। कर्मपदं कस्मिन् वचने वर्तते? बहुवचने। क्रियावाचकं पदं किं? पठितानि। कस्यां विभक्तौ अस्ति? प्रथमा विभक्तौ। क्रियावाचकं पदं कस्मिन् वचने वर्तते? बहुवचने। ध्यानेन पश्यन्तु। यदि वाक्ये कर्तृपदं तृतीया विभक्तौ, कर्मपदं क्रियावाचकपदं च समानवचने प्रथमा विभक्तौ च भवतः, तदा वाक्यं कर्मणि भवति इति ज्ञातव्यम्। एवमेव कानिचन वाक्यानि इतोपि पश्यन्तु। सुधांशुः गतवासरे परीक्षाम् अलिखत्। सुधांशुना गतवासरे परीक्षा लिखिता। सुधांशुः गतवासरे परीक्षाम् अलिखत् इति वाक्यं कर्तरि वर्तते। किमर्थम्? यतः सुधांशुः इति कर्तृपदम् एकवचने वर्तते। अलिखत् इति क्रियापदमपि एकवचने वर्तते। परीक्षाम् इति कर्मपदं च द्वितीयायां विभक्तौ अस्ति। अतः एव एतत् वाक्यं कर्तरि अस्ति। सुधांशुना गतवासरे परीक्षा लिखिता इति वाक्यं कर्तरि अस्ति,
अथवा कर्मणि? कर्मणि अस्ति। किमर्थम्? यतः अत्र कर्तृपदं सुधांशुना इति तृतीया विभक्तौ अस्ति। कर्मपदं परीक्षा इति प्रथमायां विभक्तौ एकवचने अस्ति। क्रियापदं च प्रथमा विभक्तौ एकवचने अस्ति। अतः अस्माभिः ज्ञातं यत् वाक्ये यदि कर्ता प्रथमा विभक्तौ भवति, कर्मपदं द्वितीयायां विभक्तौ भवति, यस्मिन् वचने कर्तृपदं भवति तस्मिन्नेव वचने यदि क्रियापदम् अपि भवति तर्हि तत् वाक्यं कर्तरि भवति। एवमेव यत्र वाक्ये कर्तृपदं सर्वदा तृतीयायां विभक्तौ भवति, कर्म सर्वदा प्रथमायां विभक्तौ भवति, यस्मिन् वचने कर्मपदं भवति तस्मिन्नेव वचने यदि क्रियापदम् अपि भवति तर्हि तत् वाक्यं कर्मणि भवति। क्त प्रत्ययः इतोपि केषु अर्थेषु भवति इति पश्यामः। केवलं ये धातवः सकर्मकाः भवन्ति तेषामेव कर्मणि क्त प्रत्ययः भवति। धातवः सकर्मकाः अकर्मकाः इति च द्विविधाः। अधुना मनसि प्रश्नः भवति यत् के धातवः सकर्मकाः, के च अकर्मकाः भवन्ति इति। सकर्मकधातवः नाम येषां धातूनां प्रयोगे कर्मणः आकाङ्क्षा भवति ते सकर्मकाः इति। अकर्मकाः नाम एतेषां कर्मणः आकाङ्क्षा न भवति। प्रथमं सकर्मकाणाम् उदाहरणानि पश्यन्तु। अधुना चित्रं पश्यन्तु। रामः किं करोति? रामः कौसल्यां नमति। कां नमति? कौसल्यां। रामेण कौसल्या नता। रावणः सीतां नयति। कां नयति? सीतां। रावणेन सीता नीता। भरतः लक्ष्मणं पृच्छति। कं पृच्छति? लक्ष्मणं। भरतेन लक्ष्मणः पृष्टः। सीता मृगं पश्यति। कं पश्यति? मृगं। सीतया मृगः दृष्टः। वानरः फलं खादति। किं खादति? फलं। वानरेण फलं खादितम्। बालिका दुग्धं पिबति। किं पिबति? दुग्धं। बालिकया दुग्धं पीतम्। सावधानतया पश्यन्तु। अत्र सर्वत्रापि नमति, नयति, पृच्छति, पश्यति, खादति, पिबति इति एतानि क्रियापदानि सकर्मकधातूनां सन्ति। अत्र सर्वत्र कां, कं, किम् इति कर्मणः आकाङ्क्षा वर्तते। उत्तररूपेण कर्मपदं लभ्यते। अतः एते धातवः सकर्मकाः इति कथ्यन्ते। अत्र किम् इति किं शब्दस्य द्वितीया विभक्तेः एकवचनरूपम् अस्ति इति ज्ञातव्यम्। ये धातवः सकर्मकाः भवन्ति तेषां धातूनां कर्मणि भूतकाले क्त प्रत्ययः भवति। अकर्मकाः धातवः के? येषां धातूनां योगे कर्मणः आकाङ्क्षा न भवति ते अकर्मकाः इति। हस्तात् कः पतति? हस्तात् चमसः पतति। अत्र कं पतति इति प्रश्नः भवति वा? न भवति। किमर्थं न भवति? पत् इति धातुः अकर्मकः, अतः तस्य योगे कर्मणः आकाङ्क्षा न भवति। बालकः रात्रौ 10 शेते। कः शेते? बालकः शेते। बालकः कदा शेते? रात्रौ 10 शेते। अत्र कम शेते अर्थात किसको सोता है इति प्रश्नः भवति वा? चिन्तयन्तु। नैव खलु? किमर्थम्? यतोहि शेते इति शीङ् धातुः अकर्मकः। अत्र पश्यन्तु, कतिचन वाक्यानि सन्ति। भवता शयितम्
फलेन पतितम्। बालकेन सूर्योदयात् पूर्वं प्रबुद्धम्। कृष्णेन बृन्दावने उपस्थितम्। बालकैः प्रातः स्नातम्। अत्र स्थूलाक्षरैः लिखितानि पदानि कानि? शयितम्, पतितम्, प्रबुद्धम्, उपस्थितम्, स्नातम् इति। एतानि क्तान्तपदानि, अर्थात् एतेषां पदानां निर्माणं क्त प्रत्ययस्य योजनेन जातम् अस्ति। पूर्वोक्तानि वाक्यानि पश्यामः। प्रथमं वाक्यं भवता शयितम्। अत्र भवता इति भवत् शब्दस्य पुल्लिङ्गे तृतीया विभक्तेः रूपम्। एतत् कर्तृपदम्। शयितम् इति क्त प्रत्ययान्तं पदम्। शी इति धातुः। अयं धातुः अकर्मकः, अतः अस्य कर्मणः आकाङ्क्षा न भवति। सकर्मकधातूनां कर्मणि भूतकाले क्त प्रत्ययः भवति। अकर्मकधातूनां कर्म न भवति खलु, अतः तेषां भावे क्त प्रत्ययः भवति। भावः नाम क्रिया इत्यर्थः। यथा हसितम् अर्थात् हसनक्रिया अथवा हंसना। आसितम् अर्थात् बैठना। विकसितम् अर्थात् खिलना इत्यादि। भावे यदा क्त प्रत्ययः भवति तदा वाक्यम् एवं भवति। कर्तृपदं तृतीयायां भवति, कर्मपदमेव न भवति। यथा भवता शयितम्। अत्र कर्तृपदं वर्तते भवता इति, तृतीया विभक्तौ एव वर्तते। अस्मिन् वाक्ये कर्मपदं नास्ति, अतः अत्र शी धातोः कृतः क्त इति प्रत्ययः भावे कृतः इति ज्ञातव्यम्। एवमेव सर्वाण्यपि वाक्यानि भवन्ति। अधुना ज्ञातं किल क्ता प्रत्ययः कदा भवति इति। क्ता प्रत्ययः भूतकाले सकर्मकाणां कर्मणि अकर्मकाणां भावे च भवति। अधोलिखितानि वाक्यानि ध्यानेन पठन्तु। छात्रेण पुस्तकं पठितम्। बालिकया रोटिका खादिता। पित्रा पत्रं लिखितम्। अत्र पठितं, खादिता, लिखितम् इति पदानि क्तान्तपदानि सन्ति। येषु सर्वेषु अपि अन्ते विद्यमान क्त प्रत्ययात् पूर्वम् इ इति ध्वनिः श्रूयते। एतानि अपि वाक्यानि पश्यन्तु। गोविन्देन कार्यं कृतम्। अम्बरीषेण विष्णुः स्तुतः। पितामहेन भोजनं भुक्तम्। गुरुणा शिष्यः स्मृतः। आञ्जनेयेन सीता दृष्टा। येषु वाक्येषु कृतं, स्तुतः, भुक्तं, स्मृतः, दृष्टा इति क्तान्तपदानि सन्ति। अत्र सर्वत्रापि क्त प्रत्ययात् पूर्वम् इ इति न वर्तते। लिखितम् इत्यादिषु उपर्युक्त क्त प्रत्ययान्तेषु इता इति वर्तते। स्तुतः इत्यादिषु केवलं त इत्येव वर्तते। अत्र ध्यातव्यं यत् केषाञ्चन धातूनां क्त प्रत्यये परे इ इति भवति, केषाञ्चन धातूनां क्त प्रत्यये परे इ इति न भवति इति। अधुना कतिचन पदानि पश्यामः। तत्र कः प्रत्ययः इति च लिखामः। प्रथमम् अस्ति दृष्टः इति। अत्र कः प्रत्ययः वर्तते? क्त इति प्रत्ययः। दृश् इति धातुः। दृश् क्त इति मेलनेन दृष्टः इति भवति। पठितः। अत्र अन्ते कः वर्णः श्रूयते? त इति खलु। तर्हि कः प्रत्ययः भवितुमर्हति? एवं क्त इति प्रत्ययः। अत्र मध्ये इकारः योजनीयः भवति। पठ् इ क्त इति मेलनेन पठितः इति भवति। एवमेव खाद् इ क्त इति मेलनेन
खादितः, स्मृ क्त इति मेलनेन स्मृतः, नी क्त इति मेलनेन नीतः, पृच्छ क्त इति च मेलनेन पृष्टः इति भवति। अत्र वाक्यानि कर्मणि सन्ति। येषु वाक्येषु कर्मणि विहितानि क्तान्तपदानि सन्ति। तेषाम् अर्थम् अवगम्य लङ्लकारमुपयुज्य वाक्यानां कर्तरि प्रयोगं कुर्मः। उदाहरणार्थं छात्रेण रामायणं श्रुतम्। अत्र श्रुतम् इति पदं कर्मणि क्त प्रत्ययान्तम्। वाक्यं कर्मणि वर्तते इति कथं ज्ञायते? यदि वाक्ये कर्मपदं प्रथमा विभक्तौ, कर्तृपदं तृतीया विभक्तौ च वर्तते तर्हि तत् वाक्यं कर्मणि वर्तते इति ज्ञायते। अस्मिन् वाक्ये कर्तृपदं किम्? छात्रेण इति कर्तृपदम् अस्ति। कर्मपदं किम्? रामायणम्। कर्तृपदस्य विभक्तिः का? तृतीया। कर्मपदस्य विभक्तिः प्रथमा। तर्हि वाक्यं कर्मणि वर्तते इति स्पष्टम्। कर्मणि विद्यमानं वाक्यं कर्तरि कथं भवति? कर्तरि प्रयोगे कर्ता प्रथमा विभक्तौ भवति, कर्म द्वितीया विभक्तौ भवति, क्रियापदं लङ्लकारे भवति। यदि कर्ता एकवचने वर्तते तर्हि क्रियापदमपि एकवचने एव भवति। यदि कर्ता द्विवचने तर्हि क्रिया द्विवचने। यदि च कर्ता बहुवचने तर्हि क्रिया अपि बहुवचने एव भवति। कर्ता यदि मध्यमपुरुषे भवति तर्हि क्रिया अपि मध्यमपुरुषे एव भवति। एवमेव यदि कर्ता उत्तमपुरुषे भवति तर्हि क्रियापदमपि उत्तमपुरुषे भवति। अस्मिन् वाक्ये कर्तृपदम् अस्ति छात्रा इति। तस्य प्रथमा विभक्तौ रूपं कथं भवति? छात्रः इति। कर्मपदं किम्? रामायणम् इति। अस्य द्वितीया विभक्तौ किं रूपं भवति? रामायणम् इति। धातुः अस्ति श्रु इति। तस्य लङ्लकारे किं रूपं भवति? अशृणोत्। अधुना वाक्यं कथं भवति? छात्रः रामायणम् अशृणोत्। बालकेन पाठः पठितः। एतत् वाक्यं कर्मणि वर्तते। अस्य कर्तरिप्रयोगः कथं भवति? प्रथमं कर्तृपदं द्रष्टव्यं। कर्तृपदं बालकेन इत्यस्य प्रथमा विभक्तिः बालकः इति खलु? कर्मपदं किम्? पाठः इति। तस्य द्वितीया विभक्तौ किं भवति? पाठम् इति। धातुः वर्तते पठ इति। कर्ता एकवचने वर्तते। अत्र युष्मद् शब्दरूपं नास्ति, अस्मद् शब्दरूपम् अपि नास्ति। अतः प्रथमपुरुषः भवति। अस्य लङ्लकारे प्रथमपुरुष एकवचने किं भवति? अपठत् इति। कर्तरिवाक्यम् एवं भवति बालकः पाठम् अपठत् इति। अग्रिमं वाक्यम् अस्ति नकुलेन कृष्णसर्पः दृष्टः। अत्र कर्तृपदं वर्तते नकुला इति। कर्मपदं कृष्णसर्प इति। धातुः दृश् इति। नकुलशब्दस्य प्रथमा विभक्तौ रूपं कथं भवति? नकुलः इति। कर्मपदस्य कृष्णसर्प इति शब्दस्य द्वितीया विभक्तिः कथं भवति? कृष्णसर्पम्। कर्तृपदम् एकवचने वर्तते तथा प्रथमपुरुषे वर्तते। अतः दृश् धातोः प्रथमपुरुष एकवचने अपश्यत् इति भवति। वाक्यम् एवं भवति नकुलः कृष्णसर्पम् अपश्यत्। भक्तेन पूजा कृता इति अग्रिमं वाक्यम् अस्ति। अस्य कथं भवति कर्तरिप्रयोगः? भक्तेन इति कर्तृपदम् अस्ति। अस्य प्रथमा विभक्तिः भक्तः इति भवति। पूजा इति
कर्मपदं भवति। अस्य द्वितीया भवति पूजाम् इति। कृ इति धातुः अस्ति। अस्य लङ्लकारस्य प्रथमपुरुष एकवचने अकरोत् इति रूपं भवति। तर्हि वाक्यं भवति भक्तः पूजाम् अकरोत्। जनकेन ग्रामः रक्षितः इति अग्रिमं वाक्यम् अस्ति। अस्य कथं भवति कर्तरिवाक्यं वदन्तु? जनकः ग्रामम् अरक्षत्। वानरेण कदलीफलं खादितम् इति अस्य वाक्यस्य कर्तरि वानरः कदलीफलम् अखादत् इति भवति। एतावता वयं क्तप्रत्ययः धातोः भवति इति ज्ञातवन्तः। क्तप्रत्ययः कर्मणि भावे च भवति इति पठितवन्तः। कर्तरिवाक्यं कथं भवति, कर्मणिवाक्यं कथं भवति इति ज्ञातवन्तः। क्तप्रत्ययविषये इतोपि वयम् अग्रिमेषु अभ्यासेषु पठामः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।